वाजिनाः स्वाहा इदं वास्तु पुरुषाय इदं न मम ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ఐదో ముద్ద తీసుకోమా ఓం దాతారం చ విదాతారం నిదీనం చ పతజిం సహ ఏకానారం ప్రపత్తేహం వాస్తు మే దత్తవాజినాః इदं वास्तु पुरुषाय इदं न मम ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा विश्वकर्मणो सदीक्षः तस्य धीमहि धियो यो नः प्रचोदयात् ॐ ताम आहज्जात वेदो लक्ष्मीमनपगामिनीं यश्चां हिरण्यं धूमश्चं पुरुषानहं ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ अश्वपूर्णामृतमध्याम् अस्तिनादा प्रमोदिनीं श्रियं देवी मुखवये श्रीर्मादेवी दृश्यताम् ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ काशोस्मितां हिरण्यप्राकारमार्द्धां जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्मितां पद्मवर्णां तां निहोपक्वये श्रियं ॐ भूर्भुवस्वः